अस्तु तर्हि एषः बालकः हाँ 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 जरूर जरूर एषः बालकः एषः बालकः समीपे अस्ति कुत्र अस्ति समीपे अस्ति सः बालकः सः दूरे अस्ति सः बालकः सः कः सः बालकः समीपे अस्ति अतः एषः दूरे अस्ति अतः सः अवगच्छन्ति अस्तु सिंहः सिंहः एषः सिंहः सः कः सः सिंहः उत्तमम् वानरः एषः वानरः सः कः सः वानरः उत्तमं गजः एषः गजः सः कः गजः उत्तमम् एषः बालकः एषः बालकः सः वृद्धः सः कः वृद्धः एषः सिंहः एषः सिंहः सः कः सः हरिणः उत्तमम् एषः वानरः एषः वानरः सः कः सः भल्लुकः एषः गजः सः अश्वः सः कः अश्वः उत्तमम् एषः मयूरः एषः मयूरः सः शुकः सः कः अस्तु इदानीं चिन्तयन्तु एषः हस्तः भवताम ये हाथ आप लोगों का है मतलब आप इधर ही खड़े हैं ठीक है तो फिर ये सामने हो गया है ना मैं पूछूंगा एषः कः क्या सः कः अस्तु हाँ दंडः दंडः कः दंडः कः दंडः कः वृक्षः वृक्षः उत्तमम् भिक्षुकः कः भिक्षुकः एषः भिक्षुकः नृपः कः नृपः उत्तमम् छात्रः कः छात्रः अध्यापकः कः अध्यापकः एषः छात्रः किमर्थं समीपे अस्ति अस्तु इदानीम् अभ्यासान् कुर्मः एषः कः बालकः कः सिंहः उत्तमम् कः वृद्धः कः तरुणः तरुणः कः चषकः कः घटः सः घट तरी मतलब बाएं तरफ है मतलब बोलना है ऐसा नहीं है अस्तु तरी चषकः किमस्ति दूरे अस्ति वा अथवा समीपे अस्ति घटः समीपे अस्ति वा दूरे अस्ति चषकः कुत्र अस्ति समीपे अस्ति दूरे अस्ति घटः समीपे अस्ति अस्तु तर्हि कः घटः कः चषकः उत्तमं मत्स्यः अथवा मीनः कः मीनः मकरः कः मकरः बोलना सभी को है ना अस्तु अस्तु शुकः कः शुकः मयूरः कः मयूरः समीचीनम् चंद्रः कः चंद्रः ऐसे तो चंद्रः एषः चंद्र नहीं होता है क्योंकि चांद तो इधर हमारे सामने नहीं होते हैं चांद को हम दिखा सकते हैं कि ये सह चंद्रः दिखा सकते हैं नहीं दिखा सकते ना तो
लेकिन कभी कभी दिखा सकते हैं, अरे हम संस्कृत के स्टूडेंट हैं, हम संस्कृत चांद को भी सामने लेके आएंगे। अस्तु तर्हि कः चंद्रः? एषः चंद्रः। कः सूर्यः? उत्तमम्। बिडालः। कः बिडालः? कः कुक्कुरः? एषः कुक्कुरः। अस्तु। गजः। कः गजः? एषः गजः। मूषकः। कः मूषकः? बोलना सभी को है, नहीं तो ये तो किताब में है, तो फिर मेरा रोल क्या है? ठीक है। अस्तु। इदानीम् एतावत् पर्यन्तं वयं किं पठितवन्तः? पुंलिङ्गशब्दानाम् अभ्यासः। पुंलिङ्गशब्दानाम् अभ्यासः। इदानीं यथा गजः अस्ति, बिडालः अस्ति, कुक्कुरः अस्ति, गजः अस्ति, पुंलिङ्गशब्द, अकारान्त पुंलिङ्गशब्द। अस्तु तर्हि अकारान्त पुंलिङ्गशब्द। इदानीं वयं स्त्रीलिङ्गशब्दानाम् अभ्यासं कुर्मः। एषा बालिका। एषा बालिका समीपे अस्ति। एषा बालिका। एषा बालिका। सा बालिका। का बालिका? दूरे अस्ति, अतः सा। अस्तु। समीपे अस्ति, अतः एषा। अस्तु। लता। एषा लता। का लता? सा लता। उत्तमम्। शाटिका। एषा शाटिका। का शाटिका? सा शाटिका। इसको आप लोगों को ध्यान देना होगा, यहाँ पर जो चित्र दिया हुआ है, ठीक है, ये चित्र किसको क्या बोल रहे हैं इसको भी ध्यान रखना है, नहीं तो क्या है, इसको मैं जैसे आप लोगों को बोल रहा हूँ बार बार, ये बोलने की कोई ज़रूरत नहीं, इसका उच्चारण भी सही से, जैसे शाटिका क्या है? शाटिका। का शाटिका? शाटिका। उत्तम। माला। एषा माला। सा माला। का माला? उत्तम। एषा बालिका। एषा बालिका। सा वृद्धा। का वृद्धा? सा वृद्धा। एषा लता। सा कलिका। सा कलिका। का कलिका? सा कलिका। अस्तु। भवन्तः पुस्तकं पश्यन्तु, न चेत् अत्रापि पश्यन्तु, इतस्ततः मा पश्यन्तु। अस्तु। एषा माला। सा देवता। का देवता? सा देवता। उत्तम। एषा छात्रा। एषा का? एषा छात्रा। अध्यापिका। का अध्यापिका? सा अध्यापिका। पत्रिका। का पत्रिका? पुस्तिका। का पुस्तिका? पुस्तिका। पाठशाला। का पाठशाला? गोशाला। का गोशाला? उत्तमम्। मक्षिका। का मक्षिका? पिपीलिका। का पिपीलिका? पिपीलिका। उत्तमम्। इदानीम् आकारान्त स्त्रीलिङ्गशब्द। इदानीं दीर्घ इकारान्त स्त्रीलिङ्गशब्दान् पठामः। यथा सरस्वती। सरस्वती। एषा सरस्वती। एषा सरस्वती। सा पार्वती। सा पार्वती। सा का? पार्वती। सा पार्वती। एषा जननी। एषा जननी। एषा का? जननी। सा भगिनी। सा का? का भगिनी? अस्तु। एषा लेखनी। एषा लेखनी। सा अंकनी। का अंकनी? उत्तम। एषा घटी। घटी। सा कर्तरी।
का कर्तरी एषा का एषा घटी उत्तम दर्वी का दर्वी चालनी का चालनी उत्तम अस्तु तर्हि कालता ध्यानेन पश्यन्तु का बालिका का पेटिका का शाटिका सा शाटिका समीचीनम् लेखनी का लेखनी सा लेखनी दूरे अस्ति अंकनी का अंकनी छुरिका का छुरिका चालनी का चालनी उत्तम बहु समीचीनं कर्तरी का कर्तरी बेल्यनी का बेल्यनी समीचीनं माला का माला लता का लता घटी का घटी द्विचक्रिका का द्विचक्रिका सा द्विचक्रिका समीचीनम् अध्यापिका का अध्यापिका छात्रा का छात्रा छात्रा उत्तम इदानीम् एतत् फलम् समीपे अस्ति तत् फलं दूरे अस्ति अतः तत् फलं नपुंसकलिङ्गशब्दः तर्हि एतत् किं तत् किं किं फलं तत् फलं समीचीनम् विमानयानं विमानयानं किं विमानयानं किं विमानयानं समीचीनं व्यजनं किं व्यजनं किं व्यजनं तद् अस्तु दुग्धं किं दुग्धं तत् दुग्धं क्या है तत् दुग्धम अस्तु क्या क्या है कुछ प्रॉब्लम हो रहा है हाँ बताइए अस्तु फलम किं फलम किं पुष्पम समीचीनम् विमानयानं किं विमानयानं किं लोकयानं समीचीनं व्यजनं किं व्यजनं भवनं किं भवनं समीचीनं दुग्धं किं एतद् दुग्धं जलं किं तज्जलं समीचीनं नेत्रं एतद् नेत्रम् उपनेत्रं तत् उपनेत्रं समीचीनं वातायनं सोपानं गृहं उद्यानं पर्णं शस्यं अस्तु इदानीम् एतद् किमस्ति विमानं विमानं किं विमानं तत् रेलयानं तत् किं तत् रेलयानं वातायनं किं वातायनं एतद् नास्ति तत् वातायनं किमर्थं तत् दूरे अस्ति व्यजनं एतत् व्यजनं गृहं मंदिरं पुष्पं पर्णं पर्णं उद्यानं एतत् उद्यानं सोपानं
सोपानं समीचीनम् उपनेत्रं छत्रं समीचीनं पुस्तकं तत् क्रीडनकं क्रीडनकं किमस्ति क्रीडनकं नेत्रं पत्रं समीचीनम् इदानीं मिलित्वा अभ्यासं कुर्मः पुंलिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग सर्वत्र अस्तु कः बालकः कः बालकः समीपे अस्ति अथवा दूरे अस्ति दूरे अस्ति अतः सः बालकः गृहम् एतत् गृहं समीचीनं समदर्वी समदर्वी कस्मिन् लिङ्गे अस्ति समदर्वी दीर्घैकारान्त स्त्रीलिङ्गे एषा एषा समदर्वी पाठशाला सा पाठशाला अभी तक तो कुछ प्रॉब्लम नहीं था प्रॉब्लम तो इधर ही आके होगा हाँ अस्तु दुग्धम एतत् दुग्धम दुग्धम एतत् दुग्धम नदी एषा नदी हाँ अस्तु छात्रा एषा छात्रा पर्णं तत्पर्णं समीचीनम् उत्तमम् अस्तु बालकः बालकः इधर जो कुछ भी है इसको आपको ऐसा ऐसा एतत् बोलना है और उधर जो कुछ भी है ये सा सह सा तत् बोलना है ठीक है किसके साथ कौन सा होगा ये आपको बोलना है बालकः बालिका पुस्तकं बालकः बालिका पुस्तकं समीचीनम् उत्तमम् बालकः कः बालकः एतस्य किमस्ति एषा एषा एतद् सः सा तद् ठीक इति प्रयोगं वयं कुर्मः ठीक अस्तु इदानीं चिन्तयन्तु समीपे अस्ति अनन्तरं दूरे अस्ति अत्रापि समीपे अस्ति दूरे अस्ति अस्तु तर्हि बालकः समीपे अस्ति एतत् दूरे अस्ति हाँ तर्हि बालकः सिंहः वानरः गजः एषः बालकः एषः सिंहः एषः वानरः एषः गजः वृद्धः सः वृद्धः हरिणः भल्लूकः वृक्षः न स्त्रीलिङ्गे बालिका समीपे अस्ति एषा बालिका लता अजा मयूरी वृद्धा सा वृद्धा दूरे सा कलिका माला नदी उत्तमम् नपुंसकलिङ्गे समीपे अस्ति चिन्तयन्तु दूरे अस्ति चिन्तयन्तु तर्हि फलं विमानं व्यजनं दुग्धं गृहम् अस्तु इदानीं पुष्पं तत्पुष्पं यानं जलं भवनं
उद्यानम् अवगच्छन्ति सर्वे? अस्तु। अत्र अस्मिन् पंक्तौ एष एषा एतद् अनन्तरम् अत्र सः सा तद् एतस्य उपयोगं कुर्मः। तर्हि अहं शब्दं वदामि, भवन्तः एषः एषा एतत् अथवा सः सा तत् इति वदन्तु। मन्दिरम् एतत् मन्दिरं, बालिका एषा बालिका, फलं पुष्पं, वानरः एषः वानरः, एषः वानरः, महिषी एषा महिषी, भल्लुकः भवनम् एतत् भवनं, व्याघ्रः एषः व्याघ्रः, पुस्तकं पुस्तकम्, अध्यापिका एषा अध्यापिका, बालकः एषः बालकः, छात्रा वृद्धः एषः वृद्धः। समीचीनं। सः सा तत् इति उपयोगं कुर्वन्तु। मन्दिरं बालिका, फलं पुष्पं, वानरः महिषी, भल्लुकः भवनं, व्याघ्रः पुस्तकं, सिंहः, अध्यापिका सा अध्यापिका, छात्रा वृद्धः सा छात्रा, वृद्धः सः वृद्धः। उत्तमं, बहु समीचीनम्। अस्तु। अत्र एषा एषा एतत् अनन्तरं तत्र सः सा तत्, इदानीं मिलित्वा अभ्यासः अस्ति। अस्तु। सूर्यः, कः सूर्यः? अत्र एषः एषा एतत्, अत्र एषः एषा एतत् अनन्तरं सः, अत्र सा सा तत्। अवगच्छन्ति? अस्तु। तर्हि सूर्यः, लेखनी एषा लेखनी, नदी एषा नदी, पुस्तकं वस्त्रं, नक्षत्रं वृषभः, वरुणः फलं। समीचीनम्। इदानीम् अत्र गच्छन्तु। चन्द्रः सः चन्द्रः, लेखिका मृगः सः मृगः, आकाशः, लेखनी सा लेखनी, पादरक्षा सा पादरक्षा, आकारान्त अस्ति। अस्तु। अनन्तरं दीपः सः दीपः। उत्तमम्। एतस्य अभ्यासः अत्र यथा अहं कारितवान् तत्रैव तथैव अस्ति। अत्र पश्यन्तु, अत्र संख्याम् अस्ति, संख्या अस्ति अत्र। यथा एकः अस्ति चेत् एषा एषा एतद्, अनन्तरं
2 4 9 11 एतदस्ति चेत् स सा तत् इति दृश्यते वा? अस्तु अस्तु तर्हि फलं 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 किं फलम्? एतत् फलं। घटः घटः कुत्र अस्ति? दूरे अस्ति। इधर जो कुछ भी दिया हुआ है इधर एषः और उधर जो कुछ भी संख्या दिया हुआ है उधर सः। ठीक है, ये अभ्यास करेंगे ना। शुरू शुरू में थोड़ा सा बोरिंग लग सकता है, लेकिन धीरे धीरे आप अभ्यास करेंगे ना, बहुत इंटरेस्ट इसमें आएगा। और दूसरा बात है क्या कि आप ऐसे बोलना, जितना भी बोलेंगे, जितना भी अभ्यास करेंगे, जितना बोलेंगे उतना ही अच्छा है। टाइम अस्तु तर्हि किमस्ति? फलं किं फलं? घटः सः घटः। उत्तमं। स्वर्णकारः दीपः दीपः सः दीपः। सर्वे न वदन्ति, सर्वे वदन्तु। अस्तु। पत्रिका एषा पत्रिका। पुष्पम् एतत् पुष्पम्। एतत् पुष्पं वा? छय किधर है? एतत् पुष्पं। समीचीनं। वृक्षः सः वृक्षः। उत्तमम्। अध्यापिका अध्यापिका किधर है? अस्तु। अनन्तरं पर्णं तत्पर्णं। बिडालः सः बिडालः। अश्वः सः अश्वः। पुस्तिका एषा पुस्तिका। सिंहासनं सः सिंहासनं। वानरः एषः वानरः। उपनेत्रम् एतत् उपनेत्रम्। उद्यानम् एतत् उद्यानम्। अस्तु। पाठशाला पाठशाला आकारान्त स्त्रीलिङ्गशब्द। पाठशाला पाठशाला कुत्र अस्ति? पाठशाला 16 कुत्र अस्ति? ओ ओ ओ 17। अस्तु तर्हि वातायनं किं? वातायनं तत् वातायनम्। अनन्तरं शाटिका एषा शाटिका। अनन्तरं भल्लूकः मयूरः। कक्षा कथा कुत्र अस्ति? एषा कथा। अस्तु। कथा इत्युक्ते स्टोरी। कथा। छात्रा नेत्रं दर्वी दर्वी सा दर्वी। अनन्तरं शुकः सः शुकः। कुत्र अस्ति? अस्तु। घटी एषा घटी। अनन्तरं शुचि शुचि कुत्र अस्ति? एषा शुचि। नहीं शुचि कुत्र अस्ति?
समुद्र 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 कः समुद्र समुद्र हाँ शुचि हाँ अनन्तरं लेखिका अवगच्छन्ति सर्वे अस्तु एतस्य अभ्यासम् अत्र यथा अस्ति फलम् एतत् फलम् एवं कृत्वा पुस्तके लिखित्वा आनयन्तु घर में जाकर के किताब में इसको लिखना है ठीक है इतना तक ज़्यादातर नहीं दूंगा क्योंकि आप लोगों का दूसरा भी काम है ना उसके बाद हम अभ्यास 8 अभ्यास कितना तक हुआ था अभ्यास 7 किताब में लिख के रखिए